ꯍꯥꯏ ꯃꯌꯥꯝ ꯑꯩꯈꯣꯏ ꯂꯩꯀꯥꯏꯒꯤ ꯅꯔꯥꯟ ꯈꯣꯏꯔꯝꯃꯤ ꯑꯩꯈꯣꯏ ꯇꯤꯇꯤꯌꯥ ꯅꯨꯃꯤꯠꯇ ꯑꯗꯨꯒꯤ ꯃꯌꯥꯝ ꯌꯦꯡꯃꯤꯟꯅꯁꯤ ꯁꯨꯝ ꯑꯩꯁꯨ ꯌꯦꯡꯕ ꯂꯥꯛꯏ꯫ मरिकासं खचरामरं ब्रह्मं जना सा ब्रह्मं सना शासनमन्ताय कल्पधीमहि सन्निधिम्। ॐ वैशाख मासे तृतीयां तिथौ ꯉꯁꯤ ꯃꯌꯥꯝ ꯅꯨꯃꯤꯠꯁꯦ ꯑꯩꯈꯣꯏ ꯂꯩꯀꯥꯏꯒꯤ ꯁꯃꯨꯚꯥꯁꯔꯦ ꯌꯨꯝꯊꯪꯅꯕꯒꯤ ꯅꯔꯥꯟ ꯄꯨꯖꯥ ꯇꯧꯔꯤ ꯑꯗꯨ ꯃꯌꯥꯝ ꯀꯃꯥꯏꯅ ꯇꯧꯔꯤ ꯌꯦꯡꯁꯤ ꯑꯩꯁꯨ ꯄꯣꯛꯄꯗꯒꯤꯗꯤ ꯌꯦꯡꯖꯗ꯭ꯔꯤ ꯎꯖꯗ꯭ꯔꯤ ꯑꯗꯣ ꯁꯤ ꯂꯥꯏꯁꯤꯅꯤ ꯅꯔꯥꯟ ꯍꯥꯏꯕꯁꯦ ꯁꯤ ꯌꯦꯡꯃꯤꯟꯅꯁꯤ ꯃꯌꯥꯝ ꯀꯃꯥꯏ ꯀꯃꯥꯏ ꯇꯧꯕ ꯁತ್ꯌꯅꯥꯔꯥꯌण पूजा कर्मण पूर्वकं निर्विघ्न परिश्रमार्थं पूर्वांगतेषु पूर्वांगतेन गणपतादि पंचदेवता पूजा कर्महं करिष्ये। चतुर्बाहु मातः सुरेशं दिवाम्बकरं कश्यकि कौशिकिञ्च इति दत्ता शिरसि पुष्पं दत्ता अनो ॐ गणेशा तमियागच्छ शिवागच्छ दिवाकरो आगसु केशवागच्छ चागसु कौशिकी करि यो तिष्ठु गणेशो तिष्ठु तमि त्रि तिष्ठु त्रिलोचनो यो तिष्ठु सातो ꯌꯨꯝꯕꯨꯔꯦꯝꯕꯤꯁꯤꯅ विष्णु यो ꯌꯨꯝꯕꯨꯔꯦꯝꯕ तिष्ठु कौशिकी ꯁꯤꯅ सन्निधेहि ꯕꯥꯃꯣꯟ ꯁꯣꯜꯂꯤꯁꯦ गणेश तं तथा शिव दिवाकरु सन्निधेहि केशो वेशो तथा कौशिकी सुन्दरी अस्ताधिष्ठानं सर्वे कुरुत पञ्चदेवता पञ्चदेवता एतत् पादम् एतत् आचन् ꯀꯥꯡ ꯆꯤꯛꯑꯦ एतत् पादम् आचरण ॐ गणेशादि पञ्चदेवताभ्यो नमः। एतानि ते धूपो दीपो एतानि ते धूपो दीपो फलताम्बुलादि दक्षिणा फलताम्बुलादि एतानि ते फलताम्बुलादि गणेश धूपो दीपो गणेशादि पञ्चदेवताभ्यो नमः। इति गन्धादि सम्पूज्य गणेशाय नमः नमो नित्य गणेशाय शिवाय वासते नमो केशवाय नमो शस्यसु कौशिकी कृताञ्जलि इति प्रणमेत्। ꯑꯁꯤ ꯍꯧꯖꯤꯛ ꯑꯩꯅ ꯅꯥꯔꯥꯌꯟ ꯄꯨꯖꯥ ꯇꯧꯖꯕꯁꯤꯒ ꯂꯥꯏ ꯃꯉꯥꯕꯨꯁꯨ ꯀꯧꯊꯗꯅ ꯚꯒꯋꯠ ꯄꯨꯖꯥ ꯇꯧꯖꯗꯅ ꯇꯧꯖꯔꯤꯕꯁꯦ ꯂꯥꯛꯇꯅ ꯐꯝꯕꯤꯌꯨ ꯄꯨꯖꯥ ꯂꯣꯏꯗ꯭ꯔꯤꯐꯥꯎ ꯀꯥꯏꯅꯀꯣ ꯐꯝꯕꯤꯌꯨ ꯍꯥꯏꯅ ꯑꯩꯉꯣꯟꯗ ꯅꯪ ꯉꯁꯥꯏꯒꯤ ꯀꯩꯅꯣꯁꯤꯡꯗꯣ ꯈꯟꯖꯔꯒ ꯑꯗꯨ ꯃꯇꯨꯡꯗ ꯑꯁꯤ ꯄꯨꯖꯥ ꯇꯧꯖꯒꯦ ꯍꯥꯏꯅ ꯅꯥꯔꯥꯌꯟ ꯄꯨꯖꯥ ꯇꯧꯖꯒꯦ ꯍꯥꯏꯅ ꯈꯜꯂꯒ ꯀꯩꯅꯣ ꯈꯣꯏꯔꯝꯗꯅ ꯑꯗꯨꯝ ꯈꯜꯂꯨ ꯅꯉꯣꯟꯗ ꯈꯜꯂꯒ ꯍꯧꯖꯤꯛꯀꯤ ꯄꯟꯆꯗꯦꯕꯇꯥ ꯀꯧꯕꯁꯤꯒꯤ ꯃꯥꯒꯤ ꯗꯈꯤꯅꯥ ꯑꯁꯤꯁꯤꯡꯁꯦ ꯁꯥꯝꯀꯤꯁꯣꯔ ꯗꯦꯕ ꯕꯔꯃꯅ देव बर्मन शुभ फल कामन कामना हेतु श्री नारायण सत्यनारायण पूजा कर्मणं निर्विघ्न परिसमाप्त्यर्थं पूर्वांगतेन श्री कृतो गणेश पंचदेवता पूजा प्रतिष्ठानं दक्षिणामिदं काञ्चनं ताम्बूलं ताम्रं श्री गणपतादि पंचदेवताभ्यो ध्येयं गणपतादि पंचदेवतां ध्येयं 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 तदन्तरं यथा नामगत्रे ब्रह्मणायं सम्प्रदति कृते कर्मसिद्धमस्तु यद्वैगुणं साङ्गजातं तद्दोषूपो कुसुमनाय श्री विष्णु स्मरणं करिष्ये। ॐ तद्विष्णु परमं सदा पश्यन्ति सूर्यदिव्यप्रभातम्। ॐ विष्णु ॐ ध्यायेत् शक्तं गुणातीतं गुणत्राय समन्वितं लोकनाथं त्रिलोकेशं कौशतो भावरणं हरिं पीताम्बरं शुक्लवर्णं श्रीवत्सपदभूषितं गोविन्दं गोकुल आनन्दनं ब्रह्मा दैरो विवपूजितम् इति दत्तासु शिरसि पुष्पं दत्ता। ॐ पूजा ॐ एते गणपुष्पे ॐ एते गणपुष्पे ॐ आधारशक्ताय नमः। ॐ एते गणपुष्पे ॐ Uno. Hello. ओम भगवती मोदर्ज दुग्धरम प्राणाय स्वाहा। ओम समुदाय गोमूर्ताय ओम सर्गदेवी निवृतम ओम सत्यनारायण नमः। ओम प्राणाय स्वाहा। ओम प्राणाय स्वाहा। ओम अपनाय स्वाहा। ओम समनाय स्वाहा। उदनाय स्वाहा। बाणाय स्वाहा। पुनराचमनीय सत्यनारायण नमः। पुनराचमनीय ततो यथाशक्ति मंत्र जप कुर्यत्। ओम गुज्जाति गुज्जापाहो त्र्यं गृहाणात्मकृता जपं सिद्धि भवतु। मे देवो तत्प्रसाद जनार्दन तत् प्रदक्षिण कुज्जत ओम जोनि जाने तु पापानि सर्वकालो कृतानि श्रुतानि तानि विनश्यतो प्रदवितो पदे पदात पुष्पांजलि दता स्तिभं पदे ओम जन्मनाय भक्ति वेगन पत्रं फूलं फलं जलं निवेदितञ्चो नैवेद्यं गृज्जानो वस्तु गोविन्दो तु भामरे समपये गृहाणो समुखे भूत्वा प्रसिद्ध पुरुषोत्तम हीनं मंत्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनम। कसम जत्पूजितं मया देवो परिपूर्णं तदस्तमे ओ गोम पुण्डरीकाक्ष नृसिंहो दैत्यो ऋषिकेशो जगन्नाथो वागीशं वरदाकरं सर्वगुणं गुण्योतीतं गोविन्दं गरुडध्वजं जनार्दनं जानकी जीवनं हरिं प्रणामि सदा भक्ता नारायणाय नमः। दुर्गमे विस्मये भूरे शत्रुणा पीडिते निस्तारो वसु सर्वेषु तथा निश्चु ओ भयेषुश्चो नमानुतानि संकीर्ता ईप्सितं फलमा पुनः सत्यनारायण देवं वन्देऽहं कमदं प्रभुं लीलाय विततं विश्वं जेनो तस्मै नमो नमः। परमं फलं धूपो दीपो नैवेद्यफलताम्बूलादि। ॐ सत्यनारायण खमस्यति विसर्जय फम अजि कत्पल होयमने नंग निंग।